वैष्ण्यं भवावाच ससङ्गते क्षीरस्नानं समर्पयामि क्षीरस्नानान्तरं शुद्धोदकेन स्नापयिष्ये ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वे नमो नमः भवे भवेनाति भवे भवत्समान् भवद्भवाय नमः शुद्धोदकस्नानं समर्पयामि हरदधि स्नापयिष्ये ॐ दिक्रावरण अकारिखञ्जष्णो रस्य वाजिनः सर्पिनो मुखाकृत्प्रण आयुगुङ्खितारिखत दधि स्नानं समर्पयामि दधि स्नानान्तरं शुद्धोदकेन स्नापयिष्ये ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमः बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः सदोदकस्नानं समर्पयामि अतिकृतेन स्नापयिष्ये ॐ शुक्रमसि ज्योतिरसि तेजोसि देवो वः सवितोत्पन्नात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः घटस्नानं समर्पयामि घटस्नानान्तरं सदोदकेन स्नापयिष्ये ॐ अघोरेभ्यर्थघोरेभ्यो घोरघोरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तुरूपेभ्यः सदोदकस्नानं समर्पयामि अथ मधुना स्नापयिष्ये ॐ मधुपातारिताय ते मधुच्छरन्ति सिन्धवः माध्वीर्न सन्तोषधीः मधुनक्तमतो खसमत्पार्थिवगुङ्रजः मदिथ्योरस्तु नापिता मधुमानो वनस्पतिर्मधुमागुङ्गस्तु सूर्यः माद्भिर्गावो भवन्तु नः मधुस्नानं समर्पयामि मधुस्नानान्तरं सदोदकेन स्नापयिष्ये ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् सदोदकस्नानं समर्पयामि अथ शर्करा स्नापयिष्ये ॐ स्वादोपवस दिव्याय जन्मने स्वादोरिन्द्राय सवेतुनान्मे स्वादोर्मित्राय वरुणाय वायुवे बृहस्पतये मधुमागुङ्गदाभ्यः शर्करस्नानं समर्पयामि शर्करस्नानान्तरं सदोदकेन स्नापयिष्ये ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो सदोदकस्नानं समर्पयामि।